लेपो जल्पस्यल्पं सकलमपि मुद्रा विरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः सम्मेशः सुखमखिलमात्मार्पणदृश्या सपर्यापर्यायस्तवा भवतु यन्मे विलसितम् सुधामप्यास्वाद्यां प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः करालं यतेक्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा కిరీటం వైరించం పరిహరపురః కైటబిదః కఠోరే కోటీరే స్థలసిజహి జంబారి మకుటం ప్రణమ్రే శ్వేతేషు ప్రసభం ముపయాతస్య భవనం భవస్యాభ్యుత్యావేతవాం పరిజనోక్తిర్విజయతే స్వదేహోద్భూతా विध्रुणीभिरणी माध्याभिरभ्योतो निषेव्यो नित्ये त्वां महमिति सदा भावयति यः क्षमाचर्यं तस्य तृणेन समृद्धिं तृणयतो महासम्मर्ताग्निर्विरचयति निराजनविधिम् चतुष्पष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं शतसप्तसिद्धि प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषादैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिधम् शिवशक्तिः कामः क्षितिरधरविशीतकिरणः स्मरोऽहं सशक्रस्तां धनुचपरां मारहरयः अमेरुल्लेखाभिः त्रिश्रुभिरवसानेषु घटितौ भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरन् योनिं लक्ष्मीं तृतयमिति माधौ तव मनो निदायैके नित्ये निरवधि महाभोगो रसिकः भजन्ति त्वां चिन्तामणिगुणनिबद्धक्षाक्षिवलया शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहरवक्षोरुहयुगं तवात्मानं मन्ये भगवती नवामात्मानमनघम् अतः शेषः शेषेन्त्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुस्तारदिरसि त्वमापस्त्वं भूमिस्वयं परिणताया नहि परं त्वमेव स्यात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारस्य वयोतिभावेन बिभृशे तवाज्ञाचक्रस्तं तपनशशिकोटिधृतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुनाम विषये निरालोके लोके निवसति भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानवावसितां ययौ कान्त्या यान्त्या शशिकिरणसारूप्यसरणिं विदूतां तर्ध्वान्तां विलसति च क्योरीव जगति
సమున్మీలస్త్వం విత్కమలమకరందైకరసికం భజేహం సద్వందం కిమపి మహతా మానసచరం యదాలాపాదష్టాదశ గుణిత విద్యా పరిణతి యదా దత్తే దోషాద్గుణమఖిల మద్భ్యః పయ ఇవ.